स्वाहा उदानाय स्वाहा ब्रह्मकर्णमः नैवेद्याधिपतियाजिभ्यं स्वाहा अस्ति द्रवद्राजपञ्चभूषणः आयुर्देहि असुरैः श्रियं त्वमेव च पुत्रभूप्रभूतं च ते गणनायक सर्वशूलधनो गजेन्द्रवदनं लम्बोदर सुन्दरं कश्चन्दनमधुगन्धलुब्धमधुपं व्यालुडगण्डस्थलं दन्ताघातविदारितारि त्रिविधे सिन्दूरे शोभाकरं वन्दे शयसुतां गणपति श्रीप्रद कामदं गणपतये चरणारविन्दे ध्रुवभद्राक्षपुष्पञ्जलिभूषणां यस्य लोमी स्थिता मेघा सिन्धुसागर निम्नगा मुख्यो समुद्रस्य स्थानतत्ते नमः सूर्यासमाङ्गरकार्यं जीवशुक्लकिराहवे केतुर्मे गच्छन्तु ममायुर्मूर्तमः इन्द्राग्नि वरुणाधनाधिपा शङ्करापद्मदृशौ पातु मां सर्वदा स्थानेश्वरी नमस्तुभ्यं रूपसुखप्रदायिनी स्थानकाम सदा देवी सदा मङ्गलकारिणी आवायुजगरुद्धामि शब्दा विभूचरणारिन्दे पुष्पाञ्जलि समर्पयामि। नमस्कारं। मुच्यते। ॐ गणस्य मुखे रुद्रकण्ठे विष्णु प्रकटिता अधुश्चैव शिवे ब्रह्मा मध्ये मातृवणस्थिता मुख्यसागर सप्त सप्तदिवा च मेदिनी उदरे सर्वदेहानि चिन्तयितां प्रभूते घटभुजदानि सदायु स्थान स्थिरोर्भवः। ॐ नमस्ते ध्यानपुष्पं ग्रहीता। आवाचनं कृत्वा पुण्याहं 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 एवमस्तु ज्ञापयामूचतां ब्रह्मणैभूषं भद्रगुदानं शान्तिर्भूपुत्रः गोत्रो विभीषण। विभीषण गोत्र शिवानः कामेश नामधेय कुमारस्य तस्य पितुर्लोकायोः लक्ष्मी लक्ष्मीधरनामधेयस्य पितुर्लोकाय एकविंश दिवसे अद्य एककालपुष्कर शान्तकर्मारम्भकृतेजदागारवरन्तस्तु सतीनमग्रस्ताप्रदासोमरोतु स्वस्ति न इन्द्रो पुरस्रवाः स्वस्ति नमुखा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो वरिष्ठनेमि स्वस्ति नं बृहस्पति ददातु। रुद्धन्तमन्यां अनपायिनि शुभगतान् कर्मरुद्धां पुनस्त्वादित्या रुद्रावसौ समितां पुनः ब्रह्म यजमानस्य सत्या सन्तु कामाः।